आत्मा सर्वेषामन्तस्य रतिः विष्णोः सर्वान् देवान् मनुष्यान् मृतान् परिसञ्जीवते स्वाहा यो वायुर्द्विगुणोऽन्तरात्मा सर्वेषामन्तस्य रतिः विष्णोः सर्वान् देवान् मनुष्यान् मृतान् परिसञ्जीवते स्वाहा यो वायुर्द्विगुणोऽन्तरात्मा सर्वेषामन्तस्य रतिः विष्णोः सर्वान् देवान् मनुष्यान् मृतान् परिसञ्जीवते स्वाहा यो वायुर्द्विगुणोऽन्तरा धाता पुरस्ताद्यमुदा जहार भवति अयनाय विद्यते यज्ञेन तस्य धीराः परिदानन्ति योनिम् मरीचीनां मदमिच्छन्ति वेधसः यो देवेभ्य आतपति पुरोहितः पूर्वो यो देवेभ्यो जातः रचाय ब्राह्मय रचं ब्राह्मं जनयन्तः अग्रेतदभ्रवन् यस्त्वैवं ब्राह्मणो ओम पर्याप्या अनन्तरायाद सर्वस्तमोतिरात्रमुत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वमञ्जयति स्वामिनहानन्दमङ्गलनीराजनं दर्शयामि आपदमुक्कलबाणानाथरक्षका गोविन्द निवारशोकवत्तन्वी पीताभास्यात्तनुपमा स ब्रह्म स शिवः स हरिश्चेन्द्रः सोऽक्षरः परमः स्वराट् शूरसि विष्णोर्ध्वमसि वैष्णवमसि विष्णवे त्वा पदस्य प्रियमभिपाथोऽस्यां नरो यत्र देवयवो मदन्ति गुरुक्रमस्य दहि बन्धुरित्था विष्णोः पदे परमे मग्नबुद्धः प्रतद्विष्णुस्तव देवीर्जाया मृगोनधीनः कुचरो गिरिष्टः यस्योरशत्रुषु विक्रमणेषु अधिक्षियन्ति भुवनानि विश्वा परोमात्रया तनुमावृधानते महित्वमन्वश्नवन्ते उभेते विस्मरजति पृथिव्या विष्णो देवत्वं परमस्य विद्धे विचक्रमे पृथिवीमेष एतां क्षेत्राय विष्णुर्मनुषेदशस्यन् ध्रुवातो अस्य क्षीरयोजनातः गुरुक्षितिगुं सुजनिवाचकारा त्रिर्देवः पृथिवीमेष एतां विचक्रमे सतर्च सम्महित्वा प्रविष्णुरस्तु तपसस्तदीयान् द्वे चक्षुः स्थविरस्य नाम ॐ वरं विष्णुर्वरेणीयं भर्गो माया च धीमहि तन्नो विष्णुः प्रचोदयात् स्वामिनहानन्दमङ्गलनीराजनं दर्शयामि आपदमुक्कलवाडा अनाथरक्षक गोविन्द
గోవింద ధాత్రి రమణ గోవింద గోవింద హంసవాహనారుడ గోవింద బలభద్రాయ నమః ఓం త్రివిక్రమాయ నమః మహాదేవ నమః విజయజయాయ నమః వినాయ నమః నీలాద్రి నవయాయ నమః క్షీరాబ్ది నారాయ నమః వైకుంఠాయ వాసుదేవ నమః ముకుందాయ నమః నిత్యాయ నమః ఓం అనంతాయ నమః విరించాభిక్షదాయ ఓం నిరూపాయ నమః సవర్ణముఖేతమజావీష్ట దాయినే నమః ఓం హరాయ జగతీర్థసమంత బలదాయ నమః గోవిందాయ నమః విష్ణవే నమః ఓం శ్రీయే నమః ధృత్యే నమః ఓం పవిత్రే నమః ప్రమోదాయ నమః హరణ్యే నమః మూర్తే నమః ధోణ్యే నమః భక్తే నమః श्री भौरीनाथवेद श्री श्रीनिवासस्वामिने नमः नानाविध परिमलपत्र पुष्पाक्षतैश्चाष्टोत्तरहतनामावळि पूजां सम्पूर्णं कुर्मः ओम पर्याप्त्यानन्दरायाय सर्वस्वनोतिरात्रमुत्तममहद्भवते सर्वस्याप्यै सर्वस्य वित्ते सर्वमेव तेनाप्नोति सर्वं जयति परमं पदं सदा वर्तन्ते सूरयः देवदक्षोरातनो ఏడుకొండలవాడ వెంకటరమణ గోవింద ఆమనమక్కలవాడ అనాథరక్షక గోవింద గట్టిగాసులవాడ వెంకటరమణ గోవింద మాతా మహారాజ్ఞికి జగదంబ విశ్వపాలినికి దుర్గా మాతాకి हरि ओं धाता पुरस्ताद्यं सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदम्
परमान् नित्यं विश्वन्नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विष्णुपदेवति विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणो नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरं ब्रह्मवत्तं नारायणः परः नारायणपरो ध्याता ध्यानं नारायणपरः यच्च किञ्चित् सर्वं दृश्यते श्रूयते विवा सर्वहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वसम्भवम् पद्मकोशप्रतीकाशगुं हृदयं चाप्यतोमुखम् अथानिष्ट्याविदस्यान्तेनाभ्यामुपरितिष्ठति मालमालाकुलं भाति विश्वस्यायतनं महत् सन्तरगुं शिराभिस्तुलं भत्यागोहसन्निभवम् तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वाच्चरविश्वतोमुखः अग्रभुग्विभजन् तिष्ठन्नाहारमजरकविः तिर्यगोर्धमदस्यादिरस्मयस्तस्य सन्ततः स्थापयति स्वन्देहमापादतलमस्तकः तस्य मध्ये वह्निजिघानियोर्धाव्यवस्थितः नीलतो यदमध्यस्ताद्विद्युल्लेखे विभास्वर नीलारशोकभक्तन्विभीताभास्यातनुपमा शिखाया मध्ये परमात्मा व्यवस्थितः ब्रह्मोक्षरः परमस्वराट् ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरो नमः शरदिवो देषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः तदाप आपो ज्योतिरसो अमृतं ब्रह्मा भूर्भुवस्सु वरो अथैकं विष्णवे जगं निर्वपति यज्ञो वै विष्णुः यज्ञदेवान्ततः प्रतिष्ठति श्रोत्रविभूति विष्णवे स्वाहा यज्ञाय स्वाहा स्थायै स्वाहा ॐ राजाधिराजाय प्रसज्य साहिने नमो वयं वै श्रवणाय कुर्महे कामान् कामकामाय मह्यं नारायणेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः वेदादौ स्वरप्रोक्त वेदान्ते च प्रतिष्ठितः तस्य प्रगतलीलस्य यः परः स महेश्वरः सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेकं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेव्यै च विद्महे वैष्णवत्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गः प्रचोदयात् ॐ वेदात्मनाय विद्महे हिरण्यगर्भ See, Lord Mahavishnu can distribute that to all gods because they are good people. What if he is also distribute that to the Rakshasas? They will burn everything. They will take care of everything. So, Lord Mahavishnu came in the form of Mohini and he distributed everything very plannedly. They made him to believe that they are bringing Amritam. But Lord Mahavishnu distributed Amritam to all the gods, not to the Rakshasas. So in the last Rahu and Ketu, they observed that, and then Lord Mahavishnu in the Mohini Avatara, they cut their neck. So we know Rahu and Ketu both. One will be snake body, one will be snake head. With so this is the Mohini Avatar. Lord Mahavishnu came to the came in the form of Mohini to protect the Devatas and all the world. All avatars came to protect us only. But this is the speciality of why he came in the form of Mohini.
हरे श्रीनिवास। जय बोलो मोहिनी अवतार भगवान मां विष्णु भगवान के जय। प्रजाम में गोपाय अमृतत्वाय धीमसे जातां जनिष्यमानां च अधर्मभिदं में गोपाय अमध्यायो शीततनो छद्मस्य पशुं में गोपाय ఏడుకొండలవాడ వెంకటరమణ గోవింద లక్ష్మీ రమణ గోవింద భాద్రే రమణ గోవింద కంసవాహన రమణ గోవింద మోహిని రూపదాన గోవింద జై బోలో బాలాజీ భగవాన్ కి जय बोलो माता महाराज की जगदम्बा विश्व पालने